सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। ॐ शान्तिः शान्तिः शान्तिः। संस्कृत भाषायां चत्वारः प्रत्ययाः सन्ति। सुप प्रत्ययः, तिङ् प्रत्ययः, कृत प्रत्ययः, तद्धित प्रत्ययः च। तत्र स्वादि प्रत्ययः, तद्धित प्रत्ययः च प्रातिपदिकेभ्यः भवन्ति। कृत प्रत्ययः, तिङ् प्रत्ययाश्च धातुभ्यः भवन्ति। तत्र वयं कृत प्रत्ययानां सम्प्रति विचारं कुर्मः। कृत प्रकरणे अपि विभागत्रयं वयं कृतवन्तः वा अत्र कृतम् अस्ति ग्रन्थकारेण। कृत्य प्रकरणं, पूर्वकृत प्रकरणम्, उत्तरकृत प्रकरणं। तन्मध्ये द्वितीय प्रकरणस्य विचारः अस्माकं प्रचलन् अस्ति। चतुर्णां सूत्राणां विचारं वयं कृतवन्तः। अग्रिमस्य सूत्रस्य विचारः कर्तव्यः। क प्रत्यय विधायकम् इतोपि एकं सूत्रम् अत्र लिख्यते ग्रन्थकारेण। आतश्चोपसर्गे, आतः पंचमी भक्तेः एकवचनं, च इति अव्ययम्, उपसर्गे सप्तमी भक्तेः एकवचनम्। उपसर्गे उपपदे सति, उपसर्गः यदि उपपदं स्यात् चेत् आकारान्तात् धातोः क प्रत्ययः स्यात्। आकारान्तात् धातोः क प्रत्ययः स्यात्। यथा कर्तृर्थे, कस्मिन्नर्थे भवति अयं प्रत्ययः? कर्तृर्थे भवति। प्रजानाति, प्रकर्षेण जानाति, प्रकृष्टं जानाति। अस्मिन्नर्थे प्र उपसर्गपूर्वकात् ज्ञा धातोः, प्र उपसर्गः उपपदं वर्तते यस्य ज्ञा धातोः, तस्मात् ज्ञा धातोः क प्रत्यय अनेन सूत्रेण भवति। आकारान्तः अयं धातुः, अतः अस्मात् क प्रत्ययः भवति। प्रज्ञा अग्रे वर्तते क इति एतावदेव विग्रहवाक्यम् अत्र। प्रज्ञा क अलौकिक विग्रहवाक्यं। लौकिक विग्रहवाक्यं प्रकर्षेण जानाति इति लौकिक विग्रहवाक्यं। प्रज्ञा अस्मात् क प्रत्यय कृते सति प्रज्ञा क प्रत्ययस्य ककारस्य लोपः इति संज्ञा भवति। लशक्व तद्धिते सूत्रेण इति संज्ञा भवति। इति संज्ञायां सत्यां तस्य लोपः, सूत्रेण लोपः भवति। अप्रत्ययः अवशिष्यते। प्रज्ञा अ इति अयं प्रत्ययः अजादिर्वर्तते। अच्च स्वरूपः किन्तु व्यपदेशिवद् भावेन अजादिः अपि अयं प्रत्ययः वर्तते। एकस्मिन् व्यवहारः भवति न वा? देवदत्तस्य एक एव पुत्रः, स एव ज्येष्ठः, स एव कनिष्ठः। तथैव अयं प्रत्ययः अ इति अवशिष्टः प्रत्ययः अजादिर्वर्तते। अजन्तः वा? तत्र अजन्तेन नास्ति कार्यं किमपि सम्प्रति, अजादित्वेन कार्यं। किं कार्यं वर्तते? अयं प्रत्ययः अजादिः वर्तते, आर्धातुकसंज्ञकः वर्तते, कित् वर्तते। अजादि किति गिति आर्धधातुके प्रत्यय परे सति वा इति परे सति आकारस्य लोपः भवति। धातु आकारस्य लोपः भवति। केन सूत्रेण? आतो लोप इति च इति सूत्रेण आकारस्य लोपे सति प्रज् क प्रत्ययस्य आकारं मेलयित्वा प्रज्ञ अस्य प्रातिपदिक संज्ञा भवति। कृत्तद्धित समासाष्ट सूत्रेण प्रातिपदिक संज्ञायां सत्यां स्वादि प्रत्ययाः भवन्ति। स्वादि प्रत्ययः केन सूत्रेण भवन्ति? अनेन सूत्रेण स्वादि प्रत्ययानां विधानं क्रियते। प्रत्ययविधायकं सूत्रं किं? स्वादि प्रत्ययानां विधायकं ज्ञाप् प्रातिपदिकात्। तत्र केवलं प्रत्ययानां संग्रहः वर्तते। स्वौजस्
छस् किं तत्र स्वौ औजस् अम् औषस् ताभ्यां बिस् गेभ्यां ब्यस् कसिभ्यां ब्यस् गसोस् आम् ग्योस् सुप् इति केवलमत्र प्रत्ययाः सन्ति। एतत् सूत्रं प्रत्ययानां विधानं न करोति, विधायकं सूत्रं वर्तते ज्ञाप् प्रातिपदिकात्। अनेन सूत्रेण सुप्रत्यये कृते सति प्रथमाया एकवचनस्य सुप्रत्यये कृते सति तस्य ऋत्वं विसर्गश्च भवतः तदा रूपं सिद्ध्यति प्रज्ञः। प्रकर्षे न जानाति इति प्रज्ञः। सुग्लः सुष्ठु ग्लायति, ग्लै हर्षक्षये धातोः क प्रत्यये। अयं धातुः ऐकारान्तः वर्तते, किन्तु षिद् भिन्न प्रत्ययानां विवक्षायां सत्यमेव एजन्तस्य स्थाने किं भवति, आकारादेशः भवति। आदे च उपदेशे शिति। उपदेशे एजन्ताः ये धातवः तेषाम् आकार आदेशः स्यात् षिद् भिन्न प्रत्ययानां विवक्षायां सत्याम्। षिद् भिन्न प्रत्ययाः आगच्छन्ति तदनन्तरम् आकारादेशः भवति इति न। अयमपि अत्र विचारस्य विषयः वर्तते। क प्रत्ययः भवति अनन्तरम् आकारादेशः इति न। क प्रत्ययस्य विवक्षायामेव सत्याम् इत्युक्ते क प्रत्ययं योजयितुं वयं प्रवृत्ताः भवामः, तस्मात् पूर्वमेव एचः स्थाने आकारादेशः भवति। ग्लै अत्र यः ऐकारः वर्तते तस्य स्थाने आकारादेशः भवति, धातुराकारान्तः वर्तते क प्रत्ययस्य दृष्ट्या। आकारान्तत्वात् अत्र प्रकृतेन सूत्रेण क प्रत्ययः भवति, उपसर्गः उपपदमस्ति एव। सु ग्ला अग्रे क प्रत्ययस्य अकार अवशिष्यते, धातोः आकारस्य लोपः भवति, प्रत्ययस्य आकारं मेलयित्वा सुग्ल इति प्रातिपदिकं प्रथमाया एकवचने सुग्लः सुष्ठु ग्लायति इति सुग्लः इति रूपं सिद्ध्यति। यः अत्यन्तः क्लान्तः वर्तते, ग्लै हर्षक्षय। हर्षक्षय इत्युक्ते ग्लानि इत्युक्ते किं वर्तते, क्लान्तता, थकान्। अत्यन्त एव क्लान्तः स भवति सुग्लः। चन्द्रमसः यः नाम वर्तते, सुग्लः इति तस्य नाम वर्तते वा? ग्लै हर्षक्षय इत्यस्मात् धातोः एव अर्थः भवति चन्द्रमा। चन्द्रमा तत्र अस्य धातुः कथम्? एतस्मात् एव धातुः अस्मात् धातुः ग्लै हर्षक्षय चन्द्र अत्र नपुंसकलिङ्गे, अजन्त नपुंसकलिङ्गे ग्लै धातु। तर्हि प्रातिपदिकं किं वर्तते तथैव द्रष्टव्यं भवेत्। चन्द्र चन्द्र तत्र सुष्ठु ग्लायति इति सुग्लः। अग्रे सूत्रं वर्तते गेहे कः। गेहे कः। गेहे सप्तमी भक्ति एकवचनं, कः इति प्रथमायाः एकवचनं। गेहे कर्तरि सति यदि गृहं कर्ता भवति, गेह इत्युक्ते भवति गृहं, गृहं सदनं वेश्म, तद्यदि कर्ता वर्तते तदा ग्रह धातोः क प्रत्ययः स्यात्। ग्रह धातोः क प्रत्ययः स्यात्। गृहं यदि कर्ता भवति इत्युक्ते गृह्णाति इति गृहं, गृह्णाति ग्रह उपादाने, गृह्णाति धान्यादिकं। यदि कृषकः वर्तते तस्य कृषौ भूमौ वा यद् धान्यादिकं भवति तद् धान्यादिकं सः कुत्र स्थापयति? स्वगृहे स्थापयति। गृहं किं करोति? धान्यादिकं गृह्णाति, प्राप्नोति।
ग्रहणं करोति करोति न वा न। तत् किं ग्रहणं करोति न वा करोति वयं तत्र आरोपं कुर्मः गृह्णाति गृहं किं करोति धान्यादिकं ग्रहणं करोति गृह्णाति धान्यादीनां ग्रहणं करोति गृह्णाति इति गृहं गृह्णाति अत्र कर्ता कः वर्तते गृहं गृहमेव कर्ता वर्तते धान्यादिकं किं गृह्णाति धान्यादिकं किं गृह्णाति गृहं गृह्णाति गृहमेव कर्ता वर्तते गृहम् इत्युक्ते गेहः यदि कर्ता वर्तते चेत् ग्रहधातोः क प्रत्ययः स्यात् सूत्रेण विधीयते ग्रह उपादाने धातुर्वर्तते अस्मात् धातोः क प्रत्यये कृते सति ग्रह अग्रे वर्तते क प्रत्ययस्य अकारावशिष्टः कित् प्रत्ययः वर्तते संप्रसारण विधानाय सूत्रमत्र प्रवर्तते ग्रही जा वयि व्यधि वष्टि विचति पृच्छति पृच्छति भृज्यति नाम इङ्गिति च सर्वं सूत्रं कण्ठस्थि वर्तते कथं वर्तते ग्रहीचा वयि व्यधि वष्टि विचति पृच्छति भृच्छति विचति वृश्चति पृच्छति भृज्यति नाम इङ्गिति च नव तत्र वर्तन्ते धातवः ग्रही जा वयि व्यधि वष्टि विचति पृच्छति पृच्छति भृज्यति नाम इङ्गिति च यस्मिन् सूत्रे प्रथमक्रमाङ्के वर्तते ग्रहधातुः सम्प्रसारणं सम्प्रसारणम् इज्ञणः सम्प्रसारणम् एकः स्थाने विधीयमानो यो यण स सम्प्रसारण संज्ञः क्या है एकः स्थाने विधीयमानो एक न यणः स्थाने विधीयमानो यः इक् यणः स्थाने विधीयमानः ग्रह इति रेफस्य स्थाने किं भवति यण् भवति इक् भवति ग्रह रेफस्य स्थाने इक् इक् इत्युक्ते अत्र भवति रेफः रेफे ऋकारः रेफस्य स्थाने किं भवति ऋकारः ऋकारे सति गृह इति रूपं भवति गृह इत्युक्ते केवलं रेफस्य स्थाने वरि ग्रह अत्र यः आकारः वर्तते ध्यानं यच्छन्तु ग्रहधातुः तत्र रेफस्य स्थाने ऋकारे सति स्थितिर्वर्तते ग्रि अह ग्रि अह ग्रह आसीत् न ग्रि अह तदनन्तरं ऋकारात् परे इदानीम् अकारः वर्तते कः सन्धिर्भवति अत्र सम्प्रसारणाच्च इति सूत्रेण अत्र पूर्वरूपं भवति यः अकारः वर्तते तस्य स्थाने पूर्वरूपेण रि एव भवति गृह अग्रे वर्तते प्रत्यय क प्रत्ययस्य आकारं मेलयित्वा गृह इति प्रातिपदिकं सम्पद्यते सुप्रत्यये कृते सति अयं शब्दः नपुंसके वर्तते केषाञ्चन शब्दानां स्वभावः वर्तते ते स्त्रीलिङ्गे एव प्रवृत्ता भवन्ति केचन शब्दाः पुल्लिङ्गे केचन शब्दाः स्त्रीलिङ्गे अयं शब्दः नपुंसकलिङ्गे एव प्रवृत्तः भवति अतः तत्र नपुंसकस्य एकवचने सुप्रत्ययस्य स्थाने अतों सूत्रेण अम आदेशे सति अमि पूर्वः सूत्रेण पूर्वरूपे कृते गृहम् इति रूपं सिद्धं भवति गृहं गृहम् अस्य लौकिकविग्रहवाक्यं किं जानाति भवान् गृहम् इत्युक्ते गृहमस्ति गृह्णाति इति गृहं गृह्णाति इति गृहं किं गृह्णाति धान्यादिकं गृह्णाति धान्यादिकं गृह्णाति किं गृह्णाति किं गृह्णाति तो प्रश्न कर्तृविषयकः प्रश्नः अपि किं गृह्णाति कर्मविषयकं प्रश्नः अपि किं गृह्णाति धान्यादिकं गृह्णाति किं गृह्णाति गृहं गृह्णाति गृहं धान्यादिकं गृह्णाति इत्यस्य कर्ता वर्तते गृहम् गृह्णाति इति गृहं धान्यादिकं गृह्णाति इति गृहम्
इदानीम् अणप्रत्ययविधानाय सूत्रम् अग्रिमं प्रवर्तते कर्मण्यन् कर्मण्यन् कर्मणि सप्तमीविभक्तेः एकवचनम् अण इति प्रथमायाः एकवचनं कर्मणि कर्मणि उपपदे सति कर्म यदि उपपदं भवति कर्मसंज्ञकम् यदि उपपदं भवति उपपदम् इत्युक्ते समीप उच्चारितं पदम् उपपदम् तत्तु सामान्यं वर्तते एव किन्तु सूत्रेण तस्य अर्थः सप्तम्यन्तं यद् वर्तते तद् उपपदसंज्ञकं भवति समासप्रकरणे एकं सूत्रं पाणिनिमहर्षिणा उक्तमस्ति उपपदमतिङ् इति तत्रोपपदं सप्तमीस्थं तत्रोपपदं तत्र इत्युक्ते धातोः अस्मिन् अधिकारे यद् सप्तमीस्थम् इत्युक्ते सप्तम्यन्तस्य वाच्यरूपेण स्थितं सप्तम्यन्तं यत् पदं वर्तते धातोः अस्मिन् अधिकारे सूत्रेषु यथा आतश्चोपसर्गे उपसर्गे तत्र सप्तम्यन्तं पदं सुपिस्थः सुपीति सप्तम्यन्तं पदं कर्मण्यन् कर्मणीति सप्तम्यन्तं पदं तत्र ये एतानि यानि सप्तम्यन्तानि पदानि तेषां सप्तम्यन्तानां पदानां वाच्यरूपेण स्थिताः ये कुम्भादयः यथा किं कर्म इति सप्तम्यन्तं पदं वर्तते कर्मणि कर्मणि इति सप्तम्यन्तपदस्य वाच्यं किं घटादयः घटं करोति पटं करोति तत्र कर्म संज्ञकानि भवन्ति घटादयः अतः सप्तम्यन्तं यत् कर्म इत्यादि पदं तस्य वाच्यं वर्तते घटादयः तस्य वाचकः कः घटः कर्म संज्ञकाः घटादयः घटादय पदार्थाः तेषां पदार्थानां वाचकाः ये घटादि शब्दाः घटः पटः इति एते ये शब्दाः तेषाम् उपपदसंज्ञा भवति तत्रोपपदं सप्तमीस्थम् इति सूत्रेण तत्र अनन्तरं विचारं करिष्यामः ततोपि भवन्तः एकवारं पश्यन्तु तत्र तत्पुरुषसमासप्रकरणे वर्तते सूत्रमेतत् कर्मणि अत्र सप्तम्यन्तं पदं वर्तते सप्तम्यन्तपदस्य वाच्यं वर्तते घट आदि पदार्थाः तेषां वाचकाः ये घटपटादि शब्दाः तेषाम् उपपदसंज्ञा भवति उपपदसंज्ञा कर्म यदि उपपदं कर्म इत्युक्ते किं कर्म एव कर्म भवति वा कर्मसंज्ञा येषां वर्तते कर्मसंज्ञा केषां घटादीनां किन्तु घटादी तु उपपदानि न भवितुं शक्नुवन्ति घटः पदमस्ति वा घटः पदं नास्ति तर्हि उपपदं कथं भवेत् अतः घटपदार्थस्य वाचकः यद् घटपदं घटादि पदार्थानां वाचकाः ये घटपटादि शब्दाः तेषां भवति उपपदसंज्ञा कर्मणि उपपदे सति कर्मणि कर्म यदि उपपदं वर्तते कर्मसंज्ञकं यदि उपपदं भवति तर्हि धातोः अण् प्रत्ययः स्यात् उदाहरणं यथा किं वर्तते कुम्भं करोति इति कुम्भकारः अत्र कुम्भ इति उपपदं वर्तते कुम्भ इति उपपदं वर्तते क्रीधातुर्वर्तते कुम्भं करोति इत्यत्र कुम्भ किं कारकं वर्तते कर्मकारकं वर्तते कर्मकारकमस्ति कर्मकारकं यदि उपपदं भवति तर्हि धातोः अण् प्रत्ययः स्यात् कर्तृर्थे कर्तरि अर्थे अण् प्रत्ययः स्यात् इत्युक्ते अत्र अलौकिकविग्रहवाक्यं भवति कुम्भ ङस् क्री अण् कृदन्तस्य विग्रहवाक्यं कुम्भ ङस् क्री अण् यतः क्री अण् यद्यपि अस्तु एतावत्पर्यन्तं तु क्री अण् इति एव क्री अण् कुम्भे कर्मणि उपपदे सति क्री धातोः अण् प्रत्ययः विधीयते सूत्रेण अनेन क्री अण् तदनन्तरं किं भवति
अण प्रत्यय परे सति क्री धातोः वृद्धिर्भवति। अण प्रत्यय अणित् वर्तते, अण प्रत्ययस्य आकारः अवशिष्यते, सणित् अस्ति, अतः अचोणिति सूत्रेण वृद्धिर्भवति। वृद्धौ सत्यां कार, अण प्रत्ययस्य आकारं मेलयित्वा कार, कुम्भङ्गस् कार इति। अस्यां स्थितौ अत्र समासः भवति। पूर्वं कृदन्त प्रक्रिया आसीत्, इत्युक्ते कृतवृत्तिः आसीत्। इदानीं कार इति कृदन्तं तु सम्पन्नं, किन्तु पुनः तस्य उपपदेन सह समासः कर्तव्यः अस्ति। कुम्भङ्गस् कार इत्यत्र समासः भवति। केन सूत्रेण? उपपदमतिङ् इति सूत्रेण अत्र समासः भवति। समासः पूर्वं भवति, यद्यपि अत्र कार्यद्वयं युगपत् प्राप्तं। कार अस्य प्रातिपदिक संज्ञा जाता, कार अस्य प्रातिपदिक संज्ञा जाता, अतः स्वादि प्रत्ययानाम् अत्र प्रसक्तिर्वर्तते, प्राप्तिर्वर्तते। तथा च उपपदमतिङ् इति सूत्रेण समासः अपि प्राप्तः। उभये कार्ये युगपत् प्राप्ते सति किं कर्तव्यं? तर्हि परिभाषा तत्र व्यवस्थां यच्छति यत् गतिकारक उपकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः। गतिसंज्ञकाः, कारकसंज्ञकाः, उपपदसंज्ञकाः, एतेषां कृदन्तैः सह पूर्वं समासः कर्तव्यः वा वक्तव्यः स्वादिप्रत्ययानाम् उत्पत्तेः प्राक्। स्वादिप्रत्ययानाम् उत्पत्तेः पूर्वं समासः भवति। अतः कुम्भङ्गस् कार अत्र पूर्वं समासः भवति। समासत्वात् किं भवति? सर्वस्य समुदायस्य प्रातिपदिक संज्ञा भवति। कुम्भङ्गस् कार अस्य प्रातिपदिक संज्ञा समासत्वात् कृत्तद्धित समासाष्टसूत्रेण। प्रातिपदिक संज्ञकस्य अवयवभूतः यः सुप्रत्यय वर्तते तस्य लुक् भवति। सुपो धातु प्रातिपदिकयोः सूत्रेण। स्थितिर्वर्तते कुम्भकार। कुम्भकार समास संपन्न कुम्भकार इति समासः भवति। अग्रे समासत्वेन स्वादिप्रत्ययाः आगच्छन्ति। अत्र उभयमपि कर्तुं शक्यते। तत्र ह्यः इत्युक्ते गतदिने वयं विचारं कृतवन्तः। कुम्भकार इति कृदन्तं नास्ति, वस्तुदृष्ट्या कृदन्तान्तं वर्तते, किन्तु कृदन्तमपि वक्तुं शक्यते यतः क्री धातोः यः अण् प्रत्ययः सः कर्मणि उपपदे सति भवति। कर्मणि उपपदे सति क्री धातोः अण् प्रत्ययः जातः, अतः यत् कर्म संज्ञकं पूर्वपदं वर्तते तदपि कृदन्तस्य अवयवभूतमेव मन्तव्यम्। कुम्भकार अस्य प्रातिपदिक संज्ञा समासत्वेन प्रातिपदिक संज्ञा अथवा कृदन्तत्वेन अपि प्रातिपदिक संज्ञा वक्तुं शक्यते। यद्यपि कार इत्येव कृदन्तं, किन्तु केवलं कार इति कृदन्तं कथं भवेत् यदि कर्म उपपदं न स्यात् चेत्? ज्ञायते न वा? क्री धातोः अण् प्रत्ययः कदा भवति? कर्मणि उपपदे सति भवति। अतः सर्वमेव कृदन्तस्य विग्रहवाक्यम्, अलौकिक विग्रहवाक्यं कुम्भङ्गस् क्री अण् अथवा कुम्भङ्गस् कार इति कृदन्तस्यापि विग्रहवाक्यं, समासस्यापि विग्रहवाक्यम्। अतः किं भवति? कुम्भकार इति शब्दस्य प्रातिपदिक संज्ञा भवति केन सूत्रेण? कुम्भकार अस्य शब्दस्य प्रातिपदिक संज्ञा केन सूत्रेण भवति? कठिनं वर्तते वा एतत् सूत्रं? तर्हि कुत्र वर्तते बुद्धिः? हस्तं कथं तथैव स्थापितमस्ति त्वया? हस्तः कृत्तद्धित समासाश्च इति सूत्रेण कुम्भकार अस्य शब्दस्य प्रातिपदिक संज्ञा भवति। सम्भवति न? मध्ये यत् किमपि कठिनं प्रतिभाति तत् त्यजतु। कुम्भकार अस्य प्रातिपदिक संज्ञा, प्रातिपदिक संज्ञायां सत्यां सुप्रत्यय भवति कुम्भकारः।
कुम्भकारः। अस्य लौकिकविग्रहवाक्यं किं वर्तते? कुम्भं कुम्भं करोति इति कुम्भकारः। तन्तुं वयति इति तन्तुवायः। तन्तून् वयति इति तन्तुवायः इति भवति। तत्र बहवः दृष्टान्तः। वेदं पठति इति वेदपाठः। यः वेदस्य अध्ययनं वेदं पठति वेदपाठः। हव्यं वहति इति हव्यवाहः। हव्यवाट तद्भिन्नं हव्यवाहः। अश्वम् आरोहति इति अश्वारोहः। बहूनि उदाहरणानि। कृदन्तस्य बहु विचारः कर्तव्यः। भैमीव्याख्यायां तत्र बहूनि उदाहरणानि भैमीकारेण लिखितानि सन्ति। एकस्य एकस्य सूत्रस्य बहूनि उदाहरणानि, तेषां विचारः कर्तव्यः। कर्णं धरति इति कर्णधारः इति। कर्णान् धरति, सर्वेषां कर्णान् धरति। यः कर्णधारः वर्तते सः प्रधानः वर्तते न वा? तथा तत्र किं क्रीडासमये तत्र ये 11संख्यकाः क्रीडकाः भवन्ति, तत्र यः प्रधानः वर्तते, यस्य आदेशानुसारेण सर्वे तत्र कार्याणि कुर्वन्ति, सः भवति कर्णधारः। सर्वेषां कर्णान् धरति सः स्वहस्ते, कर्णधारः वर्तते। कर्णधारः सः अपि भवति, नाविकः अपि कर्णधारः वर्तते, यः नौकां चालयति। सर्वेषां कर्णाः तस्यैव हस्ते वर्तन्ते, नाविकस्य हस्ते। सम्यक् नयति चेत् परतीरे गच्छन्ति, अन्यथा ऊर्ध्वतीरे गमिष्यन्ति। कर्ण इत्युक्ते किं? कान एव भवति। कर्णेन्द्रियं किं वर्तते? यदि शिक्षकः वर्तते वा यः शासकः वर्तते, सः किं करोति? शास्यः वर्तते वा शिष्यः वर्तते, तस्य कर्णं धरति। सः उच्चैः किं करोति? ध्वनिं करोति, रोदनं करोति, आक्रोशं करोति। इत्युक्ते यस्य हस्ते कर्णः वर्तते सः स्वामी, यस्य कर्णः वर्तते सः सेवकः भवति वा, सः तस्य अपेक्षया निकृष्टः इति तत्र प्रतीतिः भवति। एतत् उपलक्षणं वर्तते। अन्यत् किं नासिका हस्ते वर्तते वा शिखा हस्ते वर्तते इति न, कर्णम् एकं प्रधानम् इन्द्रियम्। एतद् यदि कस्यचित् हस्ते वर्तते चेत् तर्हि सः मम कर्णं गृहीतवान्। ग्रीवा वा कर्णः इति ग्रहणे सति यदि सः अस्माकं शत्रुर्भवेत् तर्हि क्रोधः आगच्छति, अन्यथा अस्माकं शासकः भवेत् ततोपि क्रोधः आगच्छति, किन्तु सः भिन्नः क्रोधः भवति। कर्णं धरति इति स्वामित्वं लक्ष्यते तस्य। स्वामित्वं वा स तस्य अधीनः वर्तते सम्प्रति, तस्य जीवनं तस्य अधीनं। क्रीडकाणां जीवनं कर्णधारस्य अधीनम्, अन्यथा सः वदिष्यति एतं निष्कासयतु, अयं सम्यक् कार्यं न करोति, अन्यम् आह्वयतु। 15 क्रीडकेषु कस्य चयनं कर्तव्यं, तत्र कर्णधारस्यापि स्वीकृतिः दृश्यते। कर्णधारः कं स्वीकर्तुम् इच्छति, तदनुसारेण क्रीडकः अन्ते आगच्छति। तथैव नौकायामपि भवति, सर्वे नाविकस्य अधीनः तस्मिन् समये, अतः स कर्णधारः। यः चालकः वर्तते, यानचालकः, सोऽपि कर्णधारः एव भवति। अस्तु, अग्रे चलामः वयम्। आतोनुपसर्गे कः? आतः पंचमी एकवचनम्, अनुपसर्गे सप्तमी एकवचनम्, कः इति प्रथमा विभक्ति एकवचनम्। इदानीम् अत्र शङ्का जायते। उपसर्गे उपपदे सति आकारान्तात् धातोः क प्रत्ययः विहितः। उपसर्गे उपपदे सति आकारान्तात् धातोः क प्रत्ययः विहितः। इदानीम् उपसर्ग भिन्ने उपपदे सति आकारान्तात् धातोः क प्रत्ययः विहितः। ज्ञायते वा? ध्यानं यच्छन्तु, इतस्ततः मा गच्छन्तु भो। उपसर्गे उपपदे सति आकारान्तात् धातोः क प्रत्ययः। उपसर्ग भिन्ने उपपदे सत्यपि आकारान्तात् धातोः क प्रत्ययः। तर्हि पूर्वं यत् सूत्रं वर्तते तस्य का आवश्यकता?
उपसर्गः उपपदं भवतु वा उपसर्गभिन्नम् उपपदं भवतु आकारान्तात् धातोः क प्रत्ययः भवत्येव। तर्हि उपसर्गे इति कथनस्य का आवश्यकता आसीत् पूर्वस्मिन् सूत्रे? शङ्का ज्ञायते वा? उपसर्ग उपपदं भवतु वा उपसर्गभिन्नम् उपपदं भवतु आकारान्तात् धातोः क प्रत्ययः भवतु वा स्यात् इति सूत्रेण विधीयते। तर्हि उपसर्ग उपपदे सत्यपि क प्रत्ययः, उपसर्ग उपपद अभावे अपि क प्रत्ययः, तर्हि केवलम् आकारान्तात् धातोः क प्रत्यय इति एव सूत्रं कर्तव्यम् आसीत्। आकारान्तात् धातोः क प्रत्ययः कदा? सुपि सुबन्त उपपदे सति। सुपि इत्यस्य अनुवर्तनं तु अत्र स्यात् एव, न स्यात् कदाचन, यतः सुपिस्थः कर्मण्यन् इति तु तत्र एव स्यात् कदाचन। कर्मण्यन् तु आतोनुपसर्गे कः अत्र तु अस्ति एव, कदाचन न स्यात्। द्वितीयपादस्य सूत्रमिदं। आतोनुपसर्गे कः अत्र तु केवलं कर्मणि अस्य अनुवृत्तिर्वर्तते। कः अभिप्रायः मम वर्तते? उपसर्गः उपपदं भवतु वा उपसर्गभिन्नम् उपपदं भवतु आकारान्तात् धातोः क प्रत्ययः विहितः। विहितः न वा? उपसर्ग उपपदे सति आतश्चोपसर्गे सूत्रेण क विहितः। उपसर्गभिन्ने उपपदे सति आकारान्तात् धातोः क विहितः। तर्हि किमपि उपपदं भवतु आकारान्तात् धातोः क प्रत्ययः भवत्येव, अयमर्थः भवेत्। किन्तु अस्य सूत्रस्य अयमर्थः न वर्तते। उपसर्गभिन्ने उपपदे सति अयमर्थः नास्ति। अत्र अनुपसर्गे इति पदं सप्तम्यन्तं वर्तते, किन्तु पंचमी विभक्ते अर्थे वर्तते। सप्तम्यन्तं पदं वर्तते, पंचमी विभक्ते अर्थे। व्यत्ययः कृतः अत्र, व्यत्ययो बहुलं सूत्रेण। यथा गतदिने उक्तं न वा कुत्रचित्, गतः एकः व्यत्ययः, व्यत्ययविषये वयं विचारं कृतवन्तः, स्मर्यते वा? एकस्मिन् स्थले व्यत्ययः कृतः। रि हलोर् न्यत्, तत्र पंचमी विभक्तेः स्थाने षष्ठी विभक्तेः प्रयोगः। तथैव अत्रापि पंचमी विभक्तेः स्थाने सप्तमी विभक्तेः प्रयोगः। तत्र षष्ठी विभक्तेः प्रयोगः, अत्र सप्तमी विभक्तेः प्रयोगः वर्तते। अर्थः पंचमी विभक्तेः ग्रहणीयः अत्र। अतः अनुपसर्गे न, तत्र नास्ति युवोः, तत्र षष्ठी विभक्ति एव अपेक्षिता। केवलं तत्र समाहारद्वन्द्वे सति पुल्लिङ्गं छान्दसम्, इतरेतरद्वन्द्वे सति एकवचनं छान्दसं, किन्तु षष्ठी विभक्तिः तत्र समीचीना। अनुपसर्गे इति पदं पंचम्यन्ते अर्थे वर्तते, पंचमी विभक्ते अर्थे। अतः अर्थः वर्तते अनुपसर्गात् धातोः, धातोः विशेषणम् एतत्। अनुपसर्गात् धातुः, उपसर्गरहितः यः धातुर्वर्तते, उपसर्गरहितः। उपपदं किम् अत्र? अत्र उपपदं वर्तते कर्मणि। कर्मण्यन् सूत्रात् कर्मणि इत्यस्य अनुवर्तनम् आगच्छति। कर्मणि उपपदे सति धातोः कः प्रत्ययः विहितः? प्रश्नः मम इदानीम्, उत्तरं यच्छन्तु। कर्मणि उपपदे सति धातोः कः प्रत्ययः विहितः? अणप्रत्ययः। अणप्रत्ययः विहितः। प्रश्नस्य स्वरूपं न जानासि। कर्मणि उपपदे सति धातोः कः प्रत्ययः विहितः? अणप्रत्ययः विहितः। केन सूत्रेण? अणप्रत्ययस्य विधानं करोति वा तत् सूत्रम्? ए मूर्खानन्द, अणप्रत्ययः केन विधीयते तत् न जानासि वा? अत्र किं कठिनता वर्तते? का कठिनता? कर्मण्यन् इति सूत्रम् अणप्रत्ययं न विदधाति वा? एतत् ज्ञातं न भवति सूत्रस्य कार्याणि। कर्मणि उपपदे सति धातुः अणप्रत्ययः स्यात् इति सूत्रम् अणप्रत्ययं विदधाति इति एतत् न ज्ञायते वा? ध्यानं यच्छन्तु, इतस्ततः मा अटन्तु।
तत्र किं वर्तते, कर्मणि उपपदे सति धातोः अण् प्रत्ययः प्राप्तः, प्राप्तः न वा कर्मण्यन् इति सूत्रेण, प्राप्तः। किन्तु एतत् सूत्रं तस्य अपवादभूतं वर्तते। एतत् सूत्रं वदति यदि कर्म उपपदं वर्तते, धातुश्च आकारान्तः, धातुर्यदि आकारान्तो भवति, तदा धातोः क प्रत्ययः न भवति, धातोः अण् प्रत्ययः न भवति, अपि तु क प्रत्ययः स्यात्। किन्तु उपसर्गरहितः धातुः अपेक्षते। उपसर्गरहितः यः आकारान्तः धातुः, तस्मात् आकारान्तात् धातोः क प्रत्ययः स्यात् कर्मणि उपपदे सति। कर्मणि उपपदे सति उपसर्गरहितात् आकारान्तात् धातोः क प्रत्ययः स्यात्। कः प्रत्ययः प्राप्तः? अण् प्रत्ययः प्राप्तः, किन्तु प्रकृतेन सूत्रेण क प्रत्ययः विहितः। अतः एतत् सूत्रं कर्मण्यन् इति सूत्रस्य अपवादभूतं सूत्रं वर्तते। येन न प्राप्ते यो विधिरारभ्यते, स तस्य अपवादः। अत्र यथा गां ददाति, गां ददाति इति विग्रहे कः प्रत्ययः भवेत्? अण् प्रत्ययः स्यात् न वा? कर्णं धरति यथा कर्णधारः, सूत्रं करोति यथा सूत्रकारः, भाष्यं करोति भाष्यकारः, तर्हि गां ददाति इति अत्रापि अण् प्रत्ययः स्यात्। यतः गो इति कर्म उपपदं वर्तते, कर्मसंज्ञकम् उपपदं, दा धातुर्वर्तते, अस्मात् धातोः अण् प्रत्ययः प्राप्तः, किन्तु प्रकृतेन सूत्रेण क प्रत्ययः विधीयते। कदा? यदि धातु उपसर्गरहितो भवति, तथा च धातुर्यदि आकारान्तः भवति, तदा धातोः कर्मणि उपपदे सति अण् प्रत्ययः न भवति, अपि तु क प्रत्ययः स्यात् इति सूत्रेण विधीयते। क प्रत्ययो भवति। सूत्रस्य अर्थं पश्यन्तु। कठिना नास्ति संस्कृतभाषा, एतावत्पर्यन्तं तस्य अभ्यासः भवतां स्यात् एव। प्रतिदिनं यदि एकाग्रतापूर्वकं वयं पठामः तर्हि कापि भाषा कठिना न भवति। यदि भवन्तः ईषदपि न जानन्ति, स भिन्नः विषयः। भवन्तः जानन्ति एव, बहुदिनपर्यन्तम् अधीतवन्तः सन्ति। अतः यदा कदाचन नूतनं पदम् आगच्छति, तदा तस्य बोधः न भवति, ततोपि किम् अनुमानं वयं कुर्मः, अर्थं वयं जानीमः एव, अरे अयम् अर्थः कदाचन स्यात्, अनुमानं तत्र भवत्येव। यतः मध्ये मध्ये ईषत् भिन्नं रूपं गच्छति एव स्यात्, मुखात् निर्गच्छेत् स्यात्, ततोपि बोधः भवेत् एव इदानीम् इति वर्तते अपेक्षा। आदन्तात् धातोः अनुपसर्गात्, धातोः विशेषणद्वयं, यः धातुः आकारान्तः वर्तते तथा च उपसर्गरहितः वर्तते। आदन्तात् धातुः अनुपसर्गात् आदन्तात् धातोः, उपसर्गरहितः आकारान्तः यः धातुः, तस्मात् धातोः कर्मणि उपपदे सति कः प्रत्ययः स्यात्। कर्मसंज्ञकं यदि उपपदं वर्तते तर्हि क प्रत्ययः स्यात्। एतत् सूत्रं कस्य अपवादं वर्तते? कर्मण्यन् सूत्रस्य अपवादभूतम्, अथवा अयं प्रत्ययः अण् प्रत्ययस्य अपवादः वर्तते। उदाहरणं गोदः इति उदाहरणं दत्तम् अत्र। गां ददाति, अत्र विग्रहवाक्यं कीदृशं भवति? गां ददाति इति विग्रहवाक्यम्। अलौकिकविग्रहवाक्यं गो गस् दा क इति प्रत्ययः वर्तते। क प्रत्ययस्य अवशिष्यते। दा धातोः आकारस्य लोपः भवति। आतो लोप इति च सूत्रं लिखितमस्ति। अनेन सूत्रेण आकारस्य लोपः भवति। लोपे सति दकारः अवशिष्टः। क प्रत्ययस्य आकारं मेलयित्वा द स्थितिः जाता गो गस् द। अत्र समासः भवति उपपदमतिं सूत्रेण।
समासे सति प्रातिपदिकसंज्ञकस्य सुप प्रत्ययस्य लुक् भवति, अदर्शनं भवति। लोपे सति गो द इति स्थिति, गो द। सुप्रत्यये जाते सति गोदः, गोदः इत्युक्ते गां ददाति इति गोदः, यः गावः दाता वर्तते स भवति गोदः, गोदः। अन्यदपि धनदः, धनं ददाति इति धनदः। पुस्तकदः, दक्षिणादः, दक्षिणां ददाति इति दक्षिणादः। चपेटिकादः, चपेटिकां ददाति। भुवं पाति इति भूपः, भुवं पाति। भू इति उपपदे सति पा धातुः क प्रत्ययः भवति अनेन सूत्रेण, भुवं पाति इति भूपः इति। उपपदम् अत्र अपेक्षते, किन्तु कर्मसंज्ञकम् उपपदं, धातुश्च उपसर्गरहितः, तदा भवति अनेन सूत्रेण क प्रत्ययः। कृतं जानाति इति कृतज्ञः, कृतं जानाति इति कृतज्ञः। कृत इति उपपदपूर्वकात् ज्या धातोः क प्रत्यये सति क प्रत्ययस्य आकारः अवशिष्यते, ज्ञा धातु आकारस्य लोपः भवति, कृतज्ञ प्रातिपदिकं भवति कृतज्ञ। सुप्रत्यये कृते सति कृतज्ञः। कृतं जानाति इति कृतज्ञः इत्युक्ते यः उपकारान् स्मरति, अरे अनेन अहं बहु उपकृतः अस्मि, बहून् उपकारान् अयं मयि कृतवान् अस्ति इति यः स्मरति स भवति कृतज्ञः। यः कृतं हन्ति स भवति कृतघ्नः। तत्र हन् धातुः भवति क प्रत्ययः, तत्र भिन्नं सूत्रं वा अग्रे मूलविभुजादिभ्यः कः इति सूत्रेण तत्र क प्रत्यये कृते सति हण धातुः उपधाया लोपः भवति, गम हन जन खन गसां लोप किञ्चनङि। तदनन्तरं हकारस्य स्थाने कुत्वं भवति, को हन्त्येर् सूत्रेण घ्न इति जायते। अकारं मेलयित्वा कृतघ्नः, कृतं हन्ति इति कृतघ्नः। नरं पाति इति नृपः, नृपः। ना नरौ नरः, नरं नरं नरौ नृन्, नृ नृभ्यां नृन् पाति नृपः। बहून् लाति इति बहुलं, बहुलः, बहुलं, बहून् अर्थान् लाति इति बहुलः इति। तत्र बहूनि उदाहरणानि सन्ति। अत्र सूत्रे अनुपसर्गे इति पदं लिखितं, तस्य किं प्रयोजनम्? अनुपसर्गे किम्? अनुपसर्गे इत्यस्य पदस्य किं प्रयोजनम् इति शङ्कायाम् उच्यते, यदि उपसर्गपूर्वकः धातुर्भवति आकारान्तः धातुः, तदा तस्मात् धातोः क प्रत्ययः न भवति, अणप्रत्ययः एव भवति। यथा गां संददाति, गां संददाति, गावं सम्यक् प्रकारेण ददाति, तथैव न ददाति, सम्यक् प्रकारेण ददाति। इदानीं दा धातुः उपसर्गरहितो न वर्तते, दा धातु उपसर्गपूर्वकः वर्तते। सम् उपसर्गपूर्वकात् दा धातोः क प्रत्ययः न भवति कर्मणि उपपदे सति, अपि तु अण् प्रत्यय एव भवति। तर्हि अण् प्रत्यये सति पश्यन्तु, गो गस् सम् दा अण्, अण् प्रत्ययः अणित् वर्तते, तस्मिन् परे सति दा धातुः युक् आगमः भवति। केन सूत्रेण? चिणि कृतोः आदन्तानां युगागमः स्यात्। चिणि इति निति कृति च परे सति अयम् अणित् कृत प्रत्यय वर्तते, तेन आकारान्तस्य धातोः युक् आगमः भवति। दाय, दाय आकार प्रत्ययं योजयित्वा दाय। पूर्वं समासः भवति, प्रातिपदिक संज्ञकस्य सुप्रत्ययस्य लुक् भवति। गोसन्दाय, गोसन्दाय इति प्रातिपदिकं प्रथमायाः एकवचने गोसन्दायः। कः प्रत्ययः अत्र अभवत्? कः प्रत्ययः? गोसन्दायः इत्यत्र कः प्रत्ययः?
युक् प्रत्ययः जातः अस्ति। दण्डः कः कुत्र वर्तते? अद्य शिवमहोदयवत् करोसि त्वं। उपरि गतवान् वा तस्य पक्कडस्य समीपं स्वीकृतवान् ईषत्? कः प्रत्ययः अत्र? गोसन्धः अण आण प्रत्ययः। किं भो कथम् अद्य न जानासि? युक् आगमः जातः अस्ति, प्रत्ययः कः तत्र वर्तते? कः प्रत्ययः तत्र जातः? अण् प्रत्ययः। केन सूत्रेण अण् प्रत्ययः भवति? कर्मण्यन् सूत्रेण अण् भवति। ध्यानं यच्छन्तु, एकाग्रतापूर्वकं शृण्वन्तु। कठिनं न किमपि वर्तते, एकाग्रतायाः अभावः एव अस्य कारणं, न तु बुद्धेः मन्दता, अनवधानता एव भवति अस्य कारणम्। अग्रे एकेन वार्तिकेनापि क प्रत्ययस्य विधानं क्रियते। मूलविभुजादिभ्यः कः? मूलविभुजादिभ्यः कः? मूलविभुजादिभ्यः पंचमी चतुर्थी विभक्तेः बहुवचनं। चतुर्थी विभक्तेः बहुवचनम्। अत्र टिप्पण्यां लिखितं तादर्थे चतुर्थी। तादर्थे चतुर्थी पहला वार्तिक चतुर्थी। इससे पहले किं? नहीं, इससे पहले कोई नहीं है चतुर्थी वाला। तर्हि न आगतं तर्हि प्रथममेव शृण्वन्तु। मूलविभजादिभ्यः चतुर्थी। तादर्थे तस्मै इदमिति तदर्थं तस्य भाव तादर्थ्यं यथा भोजनाय गच्छति। अत्र या चतुर्थीर्वर्तते, चतुर्थी विभक्तिर्भवति, सा तादर्थे चतुर्थी विभक्तिर्वर्तते। तस्मै प्रयोजनाय तदर्थं तस्मै इदमिति तदर्थं। चतुर्थी तदर्थार्थ बलिहित सुखरक्षितः। भोजनाय गच्छति इत्युक्ते भोजनार्थं गच्छति। भोजनः प्रयोजनं वर्तते गमनस्य, अतः भोजनाय इत्यत्र चतुर्थी विभक्तिः किमर्थं भवति? कथं भवति चतुर्थी विभक्तिः? तादर्थे चतुर्थी विभक्तिर्भवति। पठनाय गच्छामि, अहं पठनाय गच्छामि। अहं किं तत्र वर्तते? दक्षिणायै गच्छामि। दक्षिणायै गच्छामि, भोजनाय न गच्छामि। भोजनं तु अत्रापि लभते। तर्हि किलोमीटर् 2 किलोमीटर् परिमितं दूरम् अहं किमर्थं गच्छामि? कस्मै प्रयोजनाय? दक्षिणायै गच्छामि। तादर्थे तस्मै निमित्ताय। तादर्थे मतलब तादर्थ्यं तस्मै प्रयोजनाय, कस्मैचित् प्रयोजनाय अहम् एतत् करोमि। मम गमनं किमर्थं? मम गमनम् अटनाय वा किं तत्र वर्तते, यत् किमपि भवेत् तत्र धनार्जनाय भवति। कश्चन यः अटति वा, क्रीडकाः क्रीडन्ति, किमर्थं क्रीडन्ति? विजयाय क्रीडन्ति, यशसे क्रीडन्ति, धनाय क्रीडन्ति, सम्मानाय क्रीडन्ति। यस्य कस्यचित् प्रयोजनस्य कृते अस्माकं परिश्रमः भवति, तस्मै प्रयोजनाय यद् वयं कुर्मः तद् भवति तादर्थ्यं। तद् अस्माकं कर्म किं वर्तते? तदर्थं वर्तते। वयं पठामः, अस्माकं पठनक्रिया कस्मै प्रयोजनाय? कस्मै प्रयोजनाय वयं पठामः? मुक्त्यै पठामि, मोक्षाय, किं तत्र सम्मानाय, अथवा किं वर्तते धनाय इति। तत्र एतदेव प्रयोजनं। एषणात्रय प्रयोजनं भवति तत्र। पुत्रं तु नास्ति अस्य प्रयोजनं, किन्तु ततोपि किं लोकेशणा इत्युक्ते सम्मानप्रयोजनम् अस्य वर्तते विद्यायाः। अग्रे इदानीं वयं विचारं करिष्यामः एव। यशस्करी विद्या, विद्या यशसे वर्तते, यशः करोति। यशः इत्युक्ते प्रसिद्धिः, कीर्तिः भवति तस्य, यः विद्वान् भवति। अतः अध्ययनक्रियायाः प्रयोजनं वर्तते यशः। अतः यशसे अध्ययनं, यशसे अध्ययनं,
यशसे अत्र या चतुर्थी विभक्तिः सा कस्मिन् अर्थे वर्तते? तादर्थे तादर्थे चतुर्थी वर्तते। यशसे विद्या, विद्या कस्मै यशसे, विद्या कस्मै प्रयोजनाय वर्तते? यश रूपी यशोत्मक प्रयोजनाय, यशोरूप प्रयोजनाय वर्तते विद्या, तस्य प्रयोजनं वर्तते विद्यायाः। तथैव अत्र मूलविभुजादिभ्यः अस्य अर्थः वर्तते मूलविभुज इत्यादि शब्दानां सिद्ध्यर्थम्, इत्यादि शब्दानां सिद्ध्यर्थम्, इत्यादि शब्दानां सिद्धिः भवेत्। एतदर्थम् एतस्मै प्रयोजनाय किं भवति? क प्रत्ययः। एतेषां शब्दानां सिद्धिर्भवेत्, अतः क प्रत्ययः स्यात् इति वार्तिकेन क प्रत्ययः विधीयते। उदाहरणं यथा वर्तते मूलानि विभुजति, मूलानि विभुजति। विभुजति इत्युक्ते किं करोति? वृक्षादीनां सामान्यवृक्षादीनां यद् मूलं वर्तते तस्य मूलस्य यत् खण्डनं करोति, यः रथः किं करोति? खण्डनं करोति। यथा अस्माकं सस्यं वर्तते कृषौ, ततः यदि किञ्चित् यानं गच्छेत् चेत् अस्माकं सस्यस्य यद् मूलं वर्तते तस्य विनाशः भवेत् न वा? ज्ञातवान्? अहं किम् उक्तवान् ज्ञातवान् वा? उदाहरणं यत् अहं दत्तवान् इदानीं, शिरसः चालनं किमर्थं करोषि तर्हि? ज्ञातवान्? ध्यानं यच्छतु, यावत् भवेत् तावत्। सर्वेषां न ग्रहणं भवति, सर्वं भवति वा? अजय महोदय सम्यक् वदतु। वाक्येषु यावन्ति पदानि तावतां सर्वेषां पदानां बोधः भवति? कस्मिन् धातु? सर्वथा बोधः न भवति। अहमपि जानामि, अहमपि कश्चन वदेत् संस्कृतभाषाम्, अहं तत्र श्रवणाय उपविशामि, तदा ममापि ईषद् अनवधानं भवेत् चेत् वा अनवधानं मा भवतु, ततोपि सः वक्ता यदि कस्यचित् पदस्य प्रयोगं करोति, सः कस्मिन् अर्थे कृतवान् वा, कः प्रत्ययः तत्र वर्तते, कश्च धातुर्वर्तते, तत्र बोधः न भवति। ततोपि अनुमानं तत्र क्रियते वा अग्रे पुनः, यद्यपि अहम् ईषत् मम चित्तं स्खलितं भवति, ततोपि अहं पुनः तस्य धारणं करोमि, एकाग्रीभूय पुनः शृणोमि। अहं हतबलो न भवामि, न एतत्तु न भवति, मम बुद्धेः विषयः नास्ति, अहं ग्रहीतुं न शक्नोमि इति न। तत्र पृच्छतु, यदि भवान् न जानाति तर्हि तत्र पाठे उपविष्टाः सन्ति भवन्तः, पृच्छन्तु भवान् किं वदति, अहं न ज्ञातवान्। महोदय यथा पृष्टवान् तादर्थ्यम् इत्युक्ते किम् अस्ति, उक्तवान्। यस्य कस्यचित् प्रयोजनाय यद्वयं क्रियादिकं कुर्मः, यस्मै प्रयोजनाय तदर्थः भवति। भोजनाय गमनं, तर्हि गमनस्य प्रयोजनं किं वर्तते? भोजनं, भोजनमेव तस्य प्रयोजनं। यत् प्रयोजनं तस्मिन् अर्थे तत्र चतुर्थी विभक्तिर्भवति, भोजनाय गच्छति इति। मूलविभुजादिभ्यः कः? मूलविभुजादि शब्दानां सिद्धेः कृते सिद्ध्यर्थं किं भवति? क प्रत्ययः स्यात्। मूलानि विभुजति, मूलं वृक्षादीनां मूलं यद् वर्तते, सस्यस्य मूलम् अहम् उक्तवान्, सस्य इत्युक्ते भवति फसल। यदि अस्माकं कृषिक्षेत्रात् किञ्चित् यानं गच्छेत्, अस्मात् कृषिक्षेत्रात् किञ्चित् यानं गच्छेत्, तदा किं भवति? सस्यस्य मूलानि नष्टानि भवन्ति न वा? सस्यस्य मूलानि नष्टानि भवन्ति। कः नष्टं करोति? यद् यानं वर्तते, यः रथः वर्तते, स एव भवति मूलविभुजः। मूलानि विभुजति, मूलानि विभुजति इति विग्रहवाक्यम्। मूल इति कर्म उपपदे सति वि उपसर्गपूर्वकात् भुज धातोः कः प्रत्ययः? क प्रत्ययः। किं तत्र तस्य विधायकं सूत्रं वर्तते वा? सूत्रं नास्ति, वार्तिकं वर्तते। शब्दसिद्ध्यर्थमेव अत्र क प्रत्ययः भवति, अन्यथा अण् प्रत्ययः यदि भवेत् तर्हि मूलविभोजः किं रूपं भवेत्? मूलविभोजः। तो मूलविभुजः
इति पदं साधनीयम्। अतः मूल इति कर्म उपपदपूर्वकात् वि उपसर्गपूर्वकात् भुज धातोः क प्रत्ययः अनेन वार्तिकेन विहितः। क प्रत्यय सति किं वर्तते? विभुज क प्रत्ययस्य आकारः अवशिष्यते। विभुज कृदन्तं किं भवति? विभुज। मूल आम विभुज, मूल आम विभुज इति स्थितिर्वर्तते। सर्वस्य प्रातिपदिक संज्ञा भवति समासत्वात्। प्रातिपदिक संज्ञकस्य सुपः लुक् भवति। मूल विभुज इति शब्दः निष्पद्यते स्वादि प्रत्यय कृते सति मूल विभुजः। मूलानि विभुजति इति मूल विभुजः। यः मूलस्य खण्डनं करोति, त्रुटनं करोति, सः रथः वर्तते मूल विभुजः। अत्र मूल विभुजादि इति कथितं। तर्हि अत्र कति शब्दाः आगच्छन्ति? उच्यते अयम् आकृतिगणः वर्तते। अयम् आकृतिगणः अस्ति। यत्र यत्र क प्रत्ययः दृश्यते वा क प्रत्ययेन एव तस्य शब्दस्य सिद्धिर्भवति इति यदि अनुमीयते तदा तत्र क प्रत्ययः भवति इति बोद्धव्यम्। यथा शत्रून् हन्ति इति शत्रुघ्नः, शत्रून् हन्ति इति शत्रुघ्नः। अत्र हण धातोः क प्रत्ययः, हण धातोः क प्रत्ययः भवति। क प्रत्ययस्य आकारः अवशिष्यते। उपधा भूतस्य आकारस्य लोपः भवति। गम हन जन खन घसां लोप कीन्त्यनङि इति सूत्रेण। तदनन्तरं भो हन्तेर् निर्णयेषु सूत्रेण हकारस्य कुत्वं भवति। शत्रुघ्न इति जातं। शत्रुघ्न आकारः, क प्रत्ययस्य आकारः तस्य मेलनं कृत्वा शत्रुघ्न इति प्रातिपदिकम्। शत्रुघ्नः, कृतघ्नः इति रूपं भवति। अभ्रम्, अपो बिभर्ति इति अभ्रम्। अपः बिभर्ति, धारयति, धारणपोषणयोः। अभ्रम् इति रूपम्। ज्ञातमेतत्? आकृतिगणः इत्युक्ते किं भवति? आकृत्या स्वरूपेण, आकृति इत्युक्ते वर्तते स्वरूपं, स्वरूपं दृष्ट्वा यस्य ज्ञानं भवति। गण्यते इत्युक्ते ज्ञायते इत्युक्ते तादृशं स्वरूपं दृष्ट्वा अनुमानं भवति अत्र अयं प्रत्ययः स्यात्, कदाचन अत्र अयं प्रत्ययः स्यात्। यथा कञ्चन पुरुषं दृष्ट्वा वयं जानीमः अयं ब्राह्मणः। कथं जानीमः? तस्य रूपादिकं दृष्ट्वा तस्य शिखां वयं पश्यामः, तस्य यज्ञोपवीतं पश्यामः, तस्य विशिष्टं तेजः इत्यादिकं पश्यामः। मा भवतु, किन्तु द्वित्राणि तु बहिर्लक्षणानि सन्ति। तान् दृष्ट्वा अस्माभिः अनुमीयते, ज्ञायते अयं ब्राह्मणः इति। किं तत्र वर्तते? कथनस्य अपेक्षा न भवति अयं ब्राह्मणः अस्ति इति। शब्देन एव वयम् अनुमानं कुर्मः। भवतु अनुमानं सर्वदा सत्यमेव भवति इति न। यतः कश्चन ब्राह्मणः वर्तते किन्तु तत्र ब्राह्मणत्वं न प्रतीयते। यः कश्चन ब्राह्मणो न भवति किन्तु तथैव प्रतिभाति अयं तु ब्राह्मणः इति भवति न। बहुवारं वयं तथैव भ्रान्ताः भवामः, अयं तु ब्राह्मणः स्यात् किन्तु न भवति ब्राह्मणः। अस्ति ब्राह्मणः किन्तु वयं चिन्तयामः अयं न स्यात् ब्राह्मणः इति। ततोपि अनुमानं तु भवत्येव रूपं दृष्ट्वा। तथैव शब्दस्वरूपं दृष्ट्वापि एकम् अनुमानं भवति। शब्दस्वरूपं दृष्ट्वापि अनुमानं भवति। अयं कदाचन अस्य एव गणे स्यात्। अयं शब्दः अस्य शब्दस्य गणे एव स्यात्, समूहे एव स्यात् इति यद् ज्ञानं तदेव भवति आकृतिगणः। आकृत्या, आकृत्या इत्युक्ते स्वरूपेण, गण्यते इत्युक्ते ज्ञायते, स्वरूपेण यस्य बोधः भवति, स्वरूपं दृष्ट्वा यस्य ज्ञानं भवति, स भवति आकृतिगणः। उदाहरणम् इतोपि एकं दीयते। महीध्रः, महीं धरति, महीं धरति। मही उपपदपूर्वकात् ध्री धारणे धातोः
क प्रत्यय भवति। ध्री क, ध्री धातुः क प्रत्ययः। क प्रत्यये सति क प्रत्ययस्य आकारः अवशिष्यते। ध्री ऋकारः वर्तते, तस्य ऋकारस्य स्थाने इको यनचि सूत्रेण यणादेशः भवति। ध्री ऋकारस्य स्थाने किं भवति? रेफ आदेशः भवति। तर्हि रेफादेशे सति ध्र इति जातं। ध्र क प्रत्ययस्य आकारं मेलयित्वा ध्र इति अदन्तं जातं। ध्र मही शब्देन सह तस्य समासः भवति। महीङ्गस् ध्र इति समासः। समासस्य अवयवभूतस्य सुप् प्रत्ययस्य लुक् भवति। लुकि सति तस्य अदर्शनं। तर्हि मही ध्र किं प्रातिपदिकं? महीध्र। सुप्रत्यये कृते सति महीध्रः। महीं धरतीति महीध्रः। यः पृथ्वीं धारयति। कः धारयति पृथ्वीं? पर्वताः पृथ्वीं धारयन्ति। पर्वता एव भवन्ति महीध्राः इति। स्तम्भाः वर्तन्ते पृथिव्याः। पर्वत कौन धारण करता है? पर्वत कौन धारण करता है? सर्वेषां धारणं शेष भगवान् करोति। पृथ्वी को कैसे पर्वत धारण करती? हाँ, तदेव। यथा किं वर्तते, छदेः निर्माणं वयं कुर्मः। छदे इत्युक्ते स्ल्याब् इत्यादिकं, लेण्टल्। तस्य निर्माणसमये स्तम्भानां निर्मितिर्वयं कुर्मः न वा? स्तम्भाः भवन्ति, खम्बे तत्र भवति। तैः स्तम्भैः एव छदेः धारणं क्रियते। स्तम्भाः यदि न भविष्यन्ति तर्हि यत् छदिः वर्तते तस्य धारणं कथं भवेत्? लेण्टल् यत् वर्तते न उपरि, तस्य धारणं स्तम्भेन विना भवेत्, स्तम्भैः विना। तथैव पृथ्व्याः स्तम्भभूताः पर्वताः सन्ति एते। तेन पृथिव्यां चालनं न भवति। 10 गुणा अधिकं जलं वर्तते पृथिव्यां। पृथ्व्याम् इत्युक्ते पृथ्वी मध्ये अपि जलम् अस्ति, अधः इतस्ततः सर्वं जलमेव वर्तते। यदि पर्वताः न स्युः, न भविष्यन्ति चेत् इयं पृथ्वी जले मग्ना भविष्यति। अधिकं जलं भवेत् चेत् किं भवेत्? जलमग्ना पृथ्वी भविष्यति। किन्तु इमे पर्वताः तां सुदृढरूपेण धारयन्ति। स्तम्भभूता इति सर्वे पर्वताः। उत्तराखण्डे प्रायेण अधिके पर्वताः सन्ति। अधिके किं प्रमुखरूपेण हिमालय वर्तते, तस्यैव अङ्गभूताः, विभागभूताः, भिन्नभिन्नसंज्ञकाः पर्वताः सन्ति अत्र। वस्तुतः एकः एव पर्वतः, हिमालयपर्वतः। सर्वत्र पर्वताः भवन्ति, ते पृथ्वीं धारयन्ति। स्तम्भरूपेण पृथ्वीं धारयन्ति इति। महीध्रः इति नाम वर्तते पर्वतानां। पर्वतेन सह पृथ्वीं कः धारयति? तत्र सः भिन्नः, शेष भगवान् धारयति। तर्हि सर्वान् परमात्मा धारयति। महीध्रः। कुं धरति इति? कुद्रः। कु शब्दस्य अर्थः अपि पृथ्वी एव वर्तते। कुद्रः शब्दस्य अर्थोऽपि भवति पर्वतः। कुं धारयति इति कुद्रः। अस्तु, एतावत्पर्यन्तमेव अद्य। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति।